अल्पज्ञेषु अल्पशक्ति संपन्नेषु न संभवति। अतः परिशेषात् तत्कर्तृत्वं यत्र सिद्धं भवति सः एव ईश्वरः। तर्हि एवं परिशेषानुमानेन क्षित्यङ्कुरकर्तृत्वेन ईश्वरः सिद्धः भवति इति अस्ति अभिमतं न्यायशास्त्रविदां। तदेवाभिमतं न्यायसिद्धान्तमुक्तावल्यां भट्टाचार्येण अपि समर्थितं पोषितञ्च। तत्र अयमपि एकः प्रश्नः भवति यत् एतावान् प्रयासः ईश्वरसाधनार्थं कथं क्रियते। सर्वं वेदात् प्रसिद्धिति इति प्रसिद्धिः, वेदेषु ईश्वरः अस्ति इति बहुधा प्रोच्यते। अतः वेदप्रामाण्यादेव ईश्वरः अस्ति इति सिद्धं भवति। तर्हि कथं एवं प्रोक्तम्? एवम् अनुमानप्रयोगपुरस्सरं द्रविणप्राणायामः कथं क्रियते ईश्वरसाधनार्थम् इति? परमेवं प्रश्नः न करणीयः। ईश्वरः अस्ति न वा, ईश्वरः प्रामाणिकः अस्ति न वा, ईश्वरे प्रामाण्यं स्वीकर्तुं शक्यते न वा इति प्रश्नः अस्ति। यदि ईश्वरे एव प्रमाणं नास्ति, ईश्वरः एव सर्वजनसिद्धः नास्ति, तर्हि ईश्वररचितानां ईश्वरवचनभूतानां वेदानां ईश्वरसाधने प्रामाण्यं कथं वक्तुं शक्यते? अत्र लौकिकम् उदाहरणमपि एकम् अस्माभिः द्रष्टुं शक्यते। यदि कश्चन अप्रामाणिकः अविश्वसनीयः अनाप्तः अव्यवस्थितः जनः अस्ति, तर्हि सः जनः यदि किञ्चित् उपदिशति, किञ्चित् वदति, किञ्चित् प्रमाणत्वेन उपन्यसति, तर्हि तत्र कस्यापि आश्वासः न भवति। एतद्विपरीतं यदि कश्चन आप्तः भवति, कश्चन प्रामाणिकः भवति, समाजे यदि कश्चन पुरुषः प्रतिष्ठितः भवति, यस्य आचरणं व्यवहरणं कथनं प्रामाणिकमिति सर्वैः निर्विवादं स्वीक्रियते, तस्य वचनं प्रमाणत्वेन अस्माभिः मुक्तकण्ठेन स्वीक्रियते इति लोकेपि अनुभूयते। अतः वचनं तस्यैव प्रामाणिकं यः स्वयं प्रामाणिकः। तस्य निःश्वसितं वेदाः इति उच्यते। तस्य नाम ईश्वरस्य, परमेश्वरस्य निःश्वासभूताः, अर्थात् सहजतया ईश्वरेण निर्मिताः इमे वेदाः सन्ति इति वेदवचनस्यायम् अर्थः नैयायिकैः क्रियते। ईश्वरवचनं यत्र कुत्रापि विषये
स्वसत्ता विषयेपि तदैव प्रमाणत्वेन अभ्युपगन्तुं शक्यं यदा ईश्वरः वेदानां रचयिता वक्ता वा प्रमाणसिद्धस्य चार्वाकप्रमुखानां नास्तिकानां ईश्वरे एव सन्देहः अस्ति. सन्देहः उपस्थितश्चेत् तस्य निवारणार्थं प्रथमः प्रयासः करणीयः. सः प्रथमः प्रयासः अनुमानप्रमाणेन ईश्वरसाधनरूपः एव अस्ति यः कृतः विश्वनाथपञ्चाननभट्टाचार्येण इदं प्रथमतया. यदा अनुमानप्रमाणेन ईश्वरः सिद्धः भवति तदा प्रामाणिकेन आप्तेन परमाप्तेन ईश्वरेण उच्चरिताः इमे वेदाः अपि तत्सत्तां साधयितुं समर्थाः भवन्ति. अतः अनुमानप्रमाणेन सिद्धे ईश्वरे तद्रचिताः वेदाः अपि तत्र प्रमाणम् इति सिद्धान्तभूतं तत्त्वं मुक्तावल्यां प्रतिपादितम्. अनुमानप्रमाणेन ईश्वरे सिद्धे वेदाः अपि तत्र प्रमाणानि भवन्ति. बहूनि वेदवचनानि तत्र प्राप्तानि. तत्र यथा उदाहरणरूपेण उपन्यस्यते, द्यावा भूमि जनयन् देव एकः विश्वस्य कर्ता भुवनस्य गोप्ता इत्याद्यागमा अपि अनुसन्धेयाः इति तत्र पङ्क्तिः अस्ति मुक्तावल्यम्. अर्थात् तत्र वेदे ईश्वरेण स्वयम् उच्यते, द्यावा भूमि जनयन् देवः एकः, एकः सः देवः अस्ति यः पृथिवीं सर्वं विचित्रं संसारजातं रचयति. विश्वस्य कर्ता स एव विश्वस्य रचयिता अस्ति. भुवनस्य गोप्ता त्रिभुवनस्य अस्य सः रक्षकः अस्ति. तर्हि तत्र ईश्वरे सिद्धे ईश्वररचिताः वेदाः अपि तत्र प्रमाणभूताः भवन्ति. इदानीं तत्र एतादृशाः अपि प्रश्नाः भवन्ति यत् ईश्वरः संसारं रचयति विचित्रम्, ईश्वरः एव सृष्ट्यारम्भे आगत्य सर्वं व्यवहारं तावत् शिक्षयति, यः कोऽपि वाग्व्यवहारः सुसंस्कृतः अस्माभिः लोके क्रियते सः व्यवहारः अपि आरम्भे प्रयोज्यप्रयोजकवृद्धरूपेण उपस्थाय ईश्वरः एव तत्र कारयति करोति च. तर्हि कथं करोति? यतः प्रायः नैयायिकाः ईश्वरः सशरीरः अस्ति इति न वदन्ति, ईश्वरः निराकारः अस्ति. यद्यपि उदयनाचार्याः वदन्ति यत् ईश्वरः सशरीरी, शरीरं विना जगद्रचनां न कर्तुं शक्यते, अथ च परमाणवः एव ईश्वरस्य शरीरत्वेन स्वीकर्तुं शक्या. परम् अन्ये बहवः ईश्वरस्य नित्यत्वं स्वीकुर्वन्ति. नित्यज्ञानस्य नित्येच्छायाः नित्यायाः कृतेश्च आश्रयः ईश्वर इति अभ्युपगच्छन्ति. तर्हि एतादृशः ईश्वरः यदि निराकारः, तर्हि सः कथं सृष्ट्यारम्भे
वाग्व्यवहारादिकं प्रवर्तयितुं विभिन्नेषु पदेषु शक्तिं ग्राहयितुं वा समर्थः भवति। तत्र एतदुक्तमस्ति न्यायमर्मविज्ञैः यत् भूतावेशन्यायेन सह सृष्टिरचनां करोति। इयं सृष्टिः तया निर्मिता भूतावेशन्यायेन। अयं भूतावेशन्यायः कः अस्ति? अर्थात् यत् शरीरं मानवानां रचितं तेन तत्र शरीरे सः निराकारः प्रविशति, प्रविश्य च व्यवहरति, व्यवहारं च कृत्वा अन्यान् जनान् शिक्षयति। अयमेव भूतावेशन्यायः अस्ति। भूतः नाम प्रेतः। जीवने वयम् अवलोकयामः यत् जनः प्रेताविष्टः भवति। प्रेतः भूतः वा तत्र सामान्येषु जनेषु प्रविष्टः भवति, प्रविश्य च सः यथा वाञ्छति तथा कारयति। तथैव अयम् ईश्वरः अपि अशरीरी परं भूतेषु प्राणिषु प्रविश्य यथा साधु कर्म कर्तव्यम् अस्माभिः, यथा व्यवहर्तव्यं तथा सः आचरणपुरस्सरं स्वयं शिक्षयति। अथ च यदा शिक्षिताः बहवः भवन्ति सन्नद्धाः तर्हि सा परम्परा अग्रे पुनः अग्रे सरति। अथ च एवं सृष्टिव्यवहारः सृष्टिरचना प्रवर्तते। एवं सृष्टिरचनायाम् अशरीरिणः अपि ईश्वरस्य कथं योगदानम् इति सिद्धं भवति। ईश्वरस्य साधकाः अन्येपि बहवः हेतवः। न्यायकुसुमाञ्जलिकारिकायां श्रीमता उदयनाचार्येण उपन्यस्ताः सन्ति। ते कारिकायाम् उपन्यस्ताः हेतवः एवं विद्यन्ते। कार्यायोजनधृत्यादेः पदात् प्रत्ययतः श्रुतेः वाक्यात् संख्याविशेषाच्च